விஷ்ணு வக்ஷஸ்தலஸ்திதே பத்மாசனே பத்மஹஸ்தே பத்மாவதி நமோஸ்துதே. விஷ்ணுவின் பத்னி, லோகம் முழுவதும் ஆளும் ஜெகன் மாதா. அந்த லக்ஷ்மி எப்போதும் விஷ்ணுவின் ஹிருதயத்தில் குடிக்கொண்டு இருப்பவள் அல்லவா? அவளது ஆசனம் தாமரை மலரில் வீற்றிருப்பவள். அவளது இரு திருக்கரங்களின் அந்த தாமரையை பெற்றிருப்பவள். அந்த பத்மாவதி தாயாருக்கு எங்களது நமஸ்காரங்கள். பக்தர்களே, இன்று அந்த தாயாருக்கு மிகவும் உகந்த நாள் வெள்ளிக்கிழமை. ஆகவே இந்த சுபதினத்தில் அந்த தாயாருக்கு மணவாளர் ஸ்ரீனிவாச பெருமாளோடு நடைபெறும் திருக்கல்யாண வைபவம் இது. இதை தரிசித்து ஆதி தம்பதிகளின் திருவருள் பெற பக்தர்களை அனைவரையும் வரவேற்கிறேன். பாஞ்சராத்திர ஆகமப்படி முதலில் கலச பூஜை, அதன் பின்பு ஸ்ரீ விஸ்வக்சேனனின் ஆராதனை, பின்பு சுத்தி புண்ணியாக வாச்சனம் கைங்கரியம், அவை ஒன்றன் பின் ஒன்றாக இப்போது நடைபெற உள்ளது. அதை நாம் இந்த திரையின் வழியே தரிசிக்க இருக்கிறோம். ஒவ்வொரு வெள்ளிக்கிழமையும் தோட்டோற்சவம், அதாவது ஸ்ரீ பத்மாவதி தாயாருக்கு கோவிலிலிருந்து 100 அடி தூரத்தில் உள்ள ஒரு தோட்டத்தில் தோட்டோற்சவம் நடைபெறும். அப்படி அது தோழப்பா கார்டன், அதாவது தோழப்பா பூங்கா என்றும் வெள்ளிக்கிழமை தோட்டம் என்றும் சொல்லுவார்கள். மையத்தில் 16 தூண்களோடு ஒரு வசந்த மண்டபம் உள்ளது. அங்கே ஒவ்வொரு வெள்ளிக்கிழமையும் தாயாருக்கு அங்குதான் திருமஞ்சனமும் நடைபெறும். இதை நாம் ஒவ்வொரு வெள்ளிக்கிழமையும் ஸ்ரீ வெங்கடேஸ்வரா பக்தி தொலைக்காட்சியின் மூலம் மதியம் 3 மணிக்கு தரிசிக்கிறோம் அல்லவா? அந்த தாயார், அப்படிப்பட்ட அந்த தாயாருக்கே இதோ இப்பொழுது திருக்கல்யாண மகோத்சவத்தை சேவித்து கொண்டிருக்கிறார்கள் அர்ச்சகர் சுவாமி. தாயாரானவள் அனைத்து சம்பத்துகளையும் கொடுப்பவள். அப்படி அந்த சம்பத்களிலே அஷ்ட ஐஸ்வர்யங்களையும் கொடுப்பவள். அந்த அஷ்ட ஐஸ்வர்யங்களிலே எம்பெருமான் எப்படி தச அவதாரம் எடுத்து அனைத்து அவதாரங்களிலும் ஒரு பெயரை வைத்து கொண்டாரோ, அதே போல இவள் கூட அஷ்டலக்ஷ்மிகளாக அவதாரம் எடுத்து பக்தர்களை அருள் பாலித்து கொண்டிருக்கிறார். அப்படிப்பட்ட அந்த லக்ஷ்மி தேவி என்கின்ற பத்மாவதி தாயாரை தான் இப்பொழுது நாம் சேவித்து கொண்டுள்ளோம். பக்தர்களே, நமஸ்தேஸ்து மகாமாயே ஸ்ரீ பீட்டேசுர பூஜிதே சங்க சக்கர கதாஹஸ்தே மகாலட்சுமி நமோஸ்துதே என்று அந்த பத்மாவதி தாயாரை சேவிப்போம். பக்தர்களுக்கு சுகங்களை வாரி வாரி வழங்குவதால் திருச்சானூர் சுகப்புரி என்றும் அழைக்கப்படுகிறது. 10 ஆழ்வார்கள் மங்கள சாசனம் செய்த சிறப்புடையவள் அலர்மேல் மங்கை தாயார். வைகரி ரூபாய அலர்மேல் कामान् समर्थयन्तुनः देवैः समाभृताः पावमाने स्वस्तिगणीः सुदुघाहि घृतश्च्युतः संभृतो रसः ब्रह्मणे समृतकं हितेन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां राजापत्यं पवित्रं सतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वजा भूतं ब्रह्म पुनीमहे सुनीति सहमा पुनातो सोमस्वस्त्या वरुणः समीच्या यमो राजा अप्रमृणाभिः पुनातु मा जातवेदमोर्जयन्त्या पुनातो भूर्भुवस्सुवः संयोरावृणीमहे गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिकातु भेषजा सन्नो अस्तद्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः.
संवत्सरः रात्रिः दीक्षिता स्यात् त्रिपदेति त्रिपदा विराडिति विराट विराजमिति विराजम् आप्नोति षट् रात्रिः दीक्षितः स्यात् षट् वै ऋतवः संवत्सर इति संवत्सरः संवत्सरगिति संवत्सरः विराडिति विराट विराजमिति विराजम् आप्नोति दश रात्रिः दीक्षिता स्यात् दशाक्षरेति दशाक्षरः विराडिति विराट विराजमिति विराजम् आप्नोति द्वादश रात्रिः दीक्षितः स्यात् द्वादश मासाः संवत्सर इति संवत्सरः संवत्सर इति संवत्सरः विराडिति विराट विराजमिति विराजम् आप्नोति त्रयोदशेति त्रयः दश रात्रिः दीक्षितः स्यात् त्रयोदशेति त्रयः दश मासाः संवत्सरगिति संवत्सरः संवत्सर इति संवत्सरः विराडिति विराट विराजमिति विराजम् आप्नोति पञ्चदशेति पञ्चदश रात्रिः पञ्चदशेति पञ्चदश वै अर्धमासस्येत्यर्धमासश्च रात्रयः अर्धमासस इत्यर्धमासासः संवत्सर इति संवत्सरः आप्यते संवत्सर इति संवत्सरः विराडिति विराट विराजमिति विराजम् आप्नोति सप्तदशेति सप्तदश रात्रिः दीक्षितः स्यात् द्वादश मासाः ऋतवः सः संवत्सर इति संवत्सरः संवत्सर इति संवत्सरः विराडिति विराट विराजमिति विराजम् आप्नोति चतुर्विंशतिमिति चतुर्विंशतिः रात्रिः दीक्षितः स्यात् चतुर्विंशतिरिति चतुर्विंशतिः संवत्सरः संवत्सर इति संवत्सरः विराडिति विराट विराजमिति विराजम् आप्नोति त्रिकंशतं रात्रिः दीक्षितः स्यात् त्रिकंशदक्षरेति त्रिकंशद अक्षराः विराडिति विराट विराजमिति विराजम् आप्नोति मासं दीक्षितः स्यात् यः मासः सः संवत्सर इति संवत्सरः संवत्सर इति संवत्सरः विराडिति विराट विराजमिति विराजम् आप्नोति चतुरः मासः दीक्षितः स्यात् चतुरः वै एतां मासः वसवः विभर्होते पृथिवीं येति अजगन्ने गायत्रीं अष्टौ रुद्राः ते अन्तरिक्षं येति अजयन्ने दृष्टुभं छन्दः द्वादश आदित्याः ते दिवं येति अजयन्ने जगतीं छन्दः ततः वै ते व्यावृतमिति आवृतम् अगच्छन्ने त्रैत्यं देवानां तस्मात् द्वादश मासाः भूत्वा अग्निं जिन्वीता द्वादश मासाः संवत्सरगिति संवत्सरः संवत्सर इति संवत्सरः अग्निः चित्यः तस्य अहोरात्राणीत्यः रात्राणि इष्टकाः आप्तेष्टकमित्याप्त इष्टकं येनं चिनुते अथो इति व्यावृतमिति व्यावृतं येवाक्षति श्रैष्ठ्यं समानानां सुवर्गायेति सुभागाय वै एषः लोकाय चीयते यत् अग्निः तां यत् न अन्वारोहेदित्यनो आरोहेते सुवर्गादिति सुभागात् लोकात् यजमानः हि एतत् पृथिवीं येति अक्रमिषं प्राण इति प्राणः माहासीत् अन्तरिक्षं येति अक्रमिषं प्रजेति प्राजा माहासीत् दिवं येति अक्रमिषं सुभागन्मा इति आह एषः वै अग्नेः अन्वारोह इत्यनो आरोहः तेन येवायेनम् अन्वारोहतीत्यनो आरोहति सुवर्गस्येति सुभागस्य लोकस्य समष्ट्या इति
अच्यैयते पक्षसंहितामिति पक्षसंहितां विनुयात् कनीयागुंसाम् यज्ञकृतमिति गत्याकृतम् उपेति यात् पापीयसि अस्य आत्मनः प्रजेति प्राजा स्यात् वेदि संहितामिति वेदि संहितां विनोति जायागुंसाम् एव यज्ञकृतमिति यज्ञकृतम् उपेति येतेन अस्य आत्मनः पापीयसि प्रजेति प्राजा भवति सहस्रं चिन्विता प्रथमं चिन्वानः सहस्रसंमित इति सहस्र संमितः वै अयं लोकः इमम् एव लोकम् अभीति जयति द्विसहस्रमिति द्विसहस्रं चिन्विता द्वितीयं चिन्वानः द्विसहस्रमिति द्विसहस्रं वै अन्तरिक्षम् एव अभीति जयति त्रिसहस्रमिति त्रिसहस्रं चिन्विता तृतीयं चिन्वानः त्रिसहस्र इति त्रिसहस्रः वै असौ लोकः अमो एव लोकम् अभीति जयति जानुदघ्नमिति जानुदघ्नं चिन्विता प्रथमं चिन्वानः गायत्र्या एव इमौ लोकम् अभ्यारोहतीत्यभि आरोहति नाभिदघ्नमिति नाभिदघ्नं चिन्विता द्वितीयं चिन्वानः दृष्टुभा एव अन्तरिक्षम् अभ्यारोहतीत्यभि आरोहति ग्रीवदघ्नमिति ग्रीवदघ्नं चिन्विता तृतीयं चिन्वानः जगत्या एव अमुं लोकम् अभ्यारोहतीत्यभि आरोहति न अग्निं चित्वा रामाम् उपेति यात् अयोनौ रेदः दास्यामि इति न चित्वा अन्यस्य स्त्रियम् उपेति यात् न चित्वा काञ्चन उपेति यात् रेदः वै एतत् नीति धत्ते यत् अग्निं छिनुते यत् उपेयादित्युपायात् प्रेतसा वीतिरुध्येत अथो इति खलु आहुः अप्रजस्यमित्यप्रजस्यं तत् यत् न उपेयादित्युपायात् इति यत् रेतस्य चामिति रेतः चिजौ उपदधातीत्युपादधातीते इति एव यजमानस्य रेतः विभृतः तस्मात् उपेति यात् रेतसः अस्कन्दाय त्रीणि भावा रेतागंसि पिता पुत्रः पौत्रः यत् द्वे इति रेतः सिजौ वदध्यादित्युपदध्यात् रेतः अस्याविति छिन्द्यात् तिस्रः उपेति दधाति रेतसः सन्तत्या इति सन्तत्यैः इयं वाव प्रथमा रेतस्य इति रेतः सिगवाग् वै इयम् तस्माद् पश्यन्ति इमां पश्यन्ति वाचं वदन्तीम् अन्तरिक्षं द्वितीया प्राण इति प्राणः वै अन्तरिक्षं तस्माद् न अन्तरिक्षं पश्यन्ति न प्राणमिति प्राणम् असौ तृतीया चक्षुः वै असौ अमों पश्यन्ति चक्षुः यजुषा इमां च अमों च उपेति दधाति मनसा मध्यमां येषां लोकानां क्लृप्त्यै अथो इति प्राणानामिति प्राणानाम् इष्टः यज्ञः भृगुभिरिति भृगुभिः आसीर्दा इत्यासीहिताः वसुभिरिति वसुभिः तस्य देहे इष्टस्य वीतस्य द्रविणा इह भक्षीय इति आह स्तुतशस्त्रे इति स्तुतशस्त्रे एव एतेन दुहे पिता मातरिश्वा अच्छिद्रा पदाधाः अच्छिद्राः उषिजः पदा अन्विति चक्षु सोमः विश्वविदिति विश्वविद् नेता नेषते बृहस्पतिः उक्था मदानीत्युक्था मदानि सगं दृशते इति आह एतत् वै अग्नेः उक्तं तेन एव येनम् अन्विति सगं दृशति
सूयते वै एषः अग्नीनां यः उखायां ह्रियते यते अधः धारयेते गर्भाः प्रपादुका इति प्रपादुकाः स्युः अथो इति यथा सवादे प्रत्यवरोहतीति प्रति अवरोहति तादृक् एव तत् आसन्ति साधयति गर्भाणां धृत्यै अप्रपादायेत्यप्रपादाय अथो इति सवं एवं करोति गर्भः वै एषः यत् उख्यः योनिः सिक्यं यते सिक्याते मुखां निरोहेदिति निः ऊहेते गर्भं निरति अन्याते षडुद्याममिति षडे उद्यामं सिक्यं भवति षोडा विहित इति षोडा विहिता वै पुरुषः आत्मा च शिरः च चत्वारि अङ्गानि आत्मन् एव येनं विभक्ति प्रजापतिरिति प्रजापतिः वै एषः यत् अग्निः तस्य मुखा च उलोखलं च तौ तौ अस्या प्रजा इति प्राजाः उपेति जीवन्ति यत् मुखां च उलोखलं च उपदधातीत्युपदधाति ताभ्याम् एव यजमानः अमुस्मिन् लोके अग्निं दुहे संवत्सर इति संवत्सरः वै एषः यत् अग्निः तस्य त्रेधा विहिता इति त्रेधा विहिताः प्राजापत्या इति प्राजापत्या इति प्राजापत्याः वैष्णवीः वैश्वकर्मणिरिति वैश्वकर्मणेः अहोरात्राणीत्यः रात्राणि एव अस्य प्राजापत्या इति प्राजापत्याः यते मुख्यं बिभर्ति प्राजापत्या इति प्राजापत्याः एव तत् उपेति धत्ते यत् समिध इति समिधः आदधातीत्यादधाति वैष्णवाः वै वनस्पतयः वैष्णवीः एव तत् उपेति धत्ते यत् इष्टकाभिः अग्निं शिनोति इयं वै विश्वकर्मेति विश्वकर्माः वैश्वकर्मणिरिति वैश्वकर्मणिः एव तत् उपेति धत्ते तस्माद् आहु त्रिवृति त्रिवृते अग्निः इति तं वै यजमानः एव चिन्विता यत् अस्य अन्यः चिनुयात् यत् तं दक्षिणाभिः राधयेत् अग्निम् अस्य वृञ्जितायाः अस्य अग्निं चिनुयात् तं दक्षिणाभिः राधयेत् अग्निम् एव तत् स्पृणोति நமோ நமஹ. 16 பெற்று பெருவாழும் வாழ்க என்று பெரியோர்கள் கூறுகிறார்கள். அப்படி 16 பேறுகள் தான் என்ன? தனம், வித்யா, தானியம், வீரம், சௌபாகியம், சந்தானம், ராஜ்யம், விஜயம், அதாவது பதவி, அந்தஸ்து என்கிற அஷ்டலக்ஷ்மிகளோடு அனிமா, மகிமா, கரிமா, லகிமா, பிராப்தி, ஈசித்துவம், வசித்துவம் என்கிற அஷ்ட சித்திகளும் சேர்ந்தால் அவையே 16 பேர் ஆகுமாம். இப்படி அனைத்தையும் வழங்குபவள் செல்வத்தின் ஆசியான ஸ்ரீ மகாலட்சுமி தாயார்தான். அனைத்து செல்வங்களையும் இழந்த தேவேந்திரன் ஸ்ரீ மகாலட்சுமியை துதித்து அவளது கடாட்சத்தை பெற மீண்டும் நீங்காத செல்வங்களையும் பெற்றான் என்பது ஸ்ரீ தேவி பாகவத்திலும் ஸ்ரீ விஷ்ணு புராணத்திலும் உள்ளது. பக்தர்களே, இதோ அந்த பத்மாவதி தாயாரின் திருக்கல்யாணத்தில் இப்போது நாம் சேவித்து கொண்டிருப்பது கன்னிகா தானம். இதை திரையின் வழியாக தரிசித்து கொண்டிருக்கிறோம். பத்மாவதி தாயாரை எம்பெருமானுக்கு கன்னிகாதானம் பண்ணி கொடுக்கும் போது அதோ அந்த பத்மாவதி தேவி வெட்கத்தால் தலை குனிகிறாள். எல்லோரும் பெண் வெட்கப்படுகிறாளே என்று சொல்லிக் கொண்டிருக்க தேவி தலை குனிந்தது ஏன் தெரியுமா? அவள் கழுத்திலே ஒரு இரத்த மாலை. ஆகாஷ மகாராஜனின் புத்திரி அல்லவா? அதன் மத்தியில் ஒரு மணி. அந்த மணியில் எதிரே இருக்கும் ஸ்ரீனிவாசனின் திருமுகம்
பிரதிபலிக்கின்றதாம். அந்த மணியில் தெரிகின்ற பிம்பத்தையே பார்த்து கொண்டிருக்கிறாளாம் அந்த தாயார். அப்படிப்பட்ட அந்த தாயாருக்கு இதோ கன்னிகாதானத்தை செய்து கொண்டிருக்கிறார் அர்ச்சகர் சுவாமி. நாமும் கூட சேவிப்போம். கிருத்தயுகத்தில் இவள் ஆதிலக்ஷ்மி, திரேதா யுகத்தில் இவள் மகாலட்சுமி, துவாபர யுகத்தில் கஜலக்ஷ்மி, இந்த கலியுகத்தில் வைபவலக்ஷ்மி என்னும் அலர்மேல் மங்கை. இந்த கலியுகத்தில் தானம், ஹோமம், தபஸ் இவற்றை எல்லாத்தை விட எளிமையான வழி நாமஸ்மரணம். இதோ சேவிப்போம். पक्षं हेमन्तेन मध्यं ब्रह्मणा वै अस्य तत् पूर्वार्धमिति पूर्वार्धम् अचिनुता क्षत्रेण दक्षिणं पक्षं पशुभिरिति पशुभिः पुच्छं विशा उत्तरमित्युत्तरम् पक्षम् आशया मध्यं यः एवं विद्वान् अग्निं चिनुते ऋतुभिरित्यृतुभिः एवायेनं चिनुते अधो इति एतत् एव सर्वम् अवेति रुन्धे शृण्वन्ति येनम् अग्निं चिक्यानम् अत्ति अन्नं रोचते इयं वाव प्रथमा चितिः ओषधयः वनस्पतयः पुरीषाम् अन्तरिक्षं द्वितीया वयागंसि पुरीषाम् असौ तृतीयाः नक्षत्राणि पुरीषाम् यज्ञः चतुर्थी दक्षिणा पुरीषाम् यजमानः पञ्चमी प्रजेति प्राजा पुरीषाम् यत् त्रिचितिकमिति चिन्विता यज्ञं दक्षिणाम् आत्मा प्रजामिति प्राजाम् अन्तः अस्मादे पञ्चचितिक इति पञ्चचितिकः चेतव्यः एतत् एव सर्वं शृणोति यत् तिस्राः चितयः द्विपादिति द्विपात् यजमानः प्रतिष्ठित्या इति प्रतिष्ठित्यै पञ्चचितयः भवन्ति पाङ्गः पुरुषः आत्मा एव शृणोति पञ्चचितयः भवन्ति पञ्चभिरिति पञ्चभिः पुरीषैः अभीति ऊहति दश पद्यन्ते दशाक्षर इति दश अक्षरः वै पुरुषः यावान् एव पुरुषः अथो इति दशाक्षरेति दशाक्षरः विराडिति विराट् अन्नं विराडिति विराट् विराजीति विराजि एव अन्नाद्यैत्यन्ना अद्ये प्रति संवत्सर इति संवत्सरः वै षष्ठी चितिः ऋतवः पुरीषां षट् चितयः द्वादशासमिति पद्यन्ते द्वादश मासाः संवत्सर इति संवत्सरः संवत्सर इति संवत्सरे एव प्रतीति तिष्ठति रोहितः धूम्ररोहित इति धूम्ररोहितः कर्कन्धुरोहित इति कर्कन्धुरोहितः ते प्राजावत्या इति प्राजावत्याः बभ्रो अरुणबभ्रुरित्यरुण बभ्रुः शुकबभ्रुरिति शुकबभ्रुः ते रौद्राः श्वेतः श्वेताक्ष इति श्वेताक्षः श्वेतग्रीव इति श्वेतग्रीवः ते पितृदेवत्या इति पितृदेवत्याः तिस्रः कृष्णाः वसाः वारुण्यः तिस्रः श्वेताः वसाः सौर्यः मैत्रा बृहस्पत्या इति मैत्रा बृहस्पत्याः धूम्रललामा इति धूम्रललामाः तूपराः वृष्णिः तिरस्तेन वृष्णिः ऊर्ध्ववृष्णिरित्योर्ध्ववृष्णिः ते मारुताः भल्गोः लोहितोर्नीति लोहिता बलक्षीताः सारस्वत्याः वृषधी स्थूलवृषधीति स्थूलवृषधिः क्षुद्रवृषधीति क्षुद्रवृषधीताः वैश्वदेव्य इति वैश्वदेव्यः तिस्रः श्यामाः वसाः पौष्ण्यः तिस्रः रोहिणीः वसाः मैत्रियः ऐन्द्रावार्हस्पत्या इत्यैन्द्रावार्हस्पत्याः अरुणललामा इत्यरुणललामाः धूमराः शितिबाहुरिति शितिबाहुः अन्यतः शितिबाहुरित्यन्यतः
सितिबाहुः समन्तसितिबाहुरिति समन्तसितिबाहुर्ते ऐन्द्रा इत्यैन्द्रावायवाः सितिरन्ध्र इति सितिरन्ध्रः अन्यतः सितिरन्ध्र इत्यन्यतः सितिरन्ध्रः समन्तसितिरन्ध्र इति समन्तसितिरन्ध्रः ते मैत्रावरुणा इति मैत्रावरुणाः शुद्धबाल इति शुद्धबालः सर्वशुद्धबाल इति सर्वशुद्धबालः मणिबाल इति मणिबालः ते तिस्राः शिल्पाः वसाः वैश्वदेव्य इति वैश्वदेव्यः तिस्रः श्रेणीः परवेष्टिने सोमापौष्णा इति सोमापौष्णाः श्यामललामा इति श्यामललामाः धूपराः ऋषभः वामनः ऐन्द्रावरुणा इत्यैन्द्रावरुणा सितिकाकुदिति सितिकाकुदे सितिपृष्ठ इति सितिपृष्ठः सितिभसते ते ऐन्द्रावार्हस्पत्या इत्यैन्द्रावार्हस्पत्याः सितिपादिति सितिपा सित्याष्ठ इति सिति ओष्ठा सितिभ्रुरिति सितिभ्रुः ते ऐन्द्रावैष्णवा इत्यैन्द्रा वैष्णवाः तिस्राः सिद्धाः वसाः वैश्वकर्मण्य इति वैश्वकर्मण्यः तिस्रः धात्रे वृषोदरा इति वृषोदराः ऐन्द्रापौष्णा इत्यैन्द्रापौष्णाः श्वेतललामा इति श्वेतललामाः तूपराः कर्णाः त्रयः यामाः सौम्याः त्रयः सुदिङ्गाः अग्नये यविष्ठाय त्रयः नकुलाः तिस्रः रोहिणीः इति त्रि अव्यहताः वसूरां तिस्रः अरुणाः ताः रुद्राणां सोमैन्द्र इति सोम ऐन्द्राः बभ्रुललामा इति बभ्रुललामाः उपराः शुण्ठाः त्रयः वैष्णवाः अधिलोदकर्णा इत्यधिलोदकर्णाः त्रयः विष्णवे उरुक्रमायेत्युरुक्रमाय लप्सुदिनः त्रयः विष्णवे उरुगायायेत्युरुगायाय पञ्चावीरिति पञ्च तिस्रा आदित्यानां त्रिवत्सा इति त्रिवत्साः तिस्रः अङ्गिरसा ऐन्द्रा वैष्णवा इत्यैन्द्रा वैष्णवाः गौरललामा इति गौरललामाः तूपराः इन्द्राय राज्ञे पृष्ठा इति सितिपृष्ठाः इन्द्राय अधिराजायेत्यधिराजाय त्रयः सितिककुद इति सितिककुदः इन्द्राय स्वराज्ञे इति स्वराज्ञे त्रयः सितिभसद इति सितिभसदः तिस्रः दुर्योक्यः साध्यानां तिस्रः पट्टौक्यः विश्वेषां देवानाम् आग्नेन्द्राः कृष्णेन्द्राः कृष्णललामा इति कृष्णललामाः तूपराः आदित्यैत्रयः रोहितैता इति रोहिता एताः इन्द्राण्यै त्रयः कृष्णैता इति कृष्णा एताः गुप्पैः त्रयः अरुणैता इत्यरुणा तिस्रः धेनवः रागायै त्रयः अनड्वाः सुनीवाल्यै आग्ना वैष्णवा इत्याग्ना वैष्णवाः रोहितललामा इति रोहितललामाः उपराः सौम्याः त्रयः विसङ्गाः सोमाय त्रयः सारङ्गाः वार्जन्याः नभोरूपा इति नभारूपाः तिस्रः अजाः मलहाः इन्द्राण्यै तिस्रः मेष्याः द्यावा पृथिव्या आदित्याः द्यावा पृथिव्या इति द्यावा पृथिव्याः मालङ्गाः तूपराः वारुणाः त्रयः कृष्णललामा इति कृष्णललामाः राज्ञे त्रयः रोहितललामा इति रोहितललामाः वरुणाय ऋषा दश इति ऋषा
अदसे त्रयः अरुणललामा इत्यरुणललामाः शिल्पाः त्रयः वैश्वदेवा इति वैश्वदेवाः त्रयः कृष्णया सर्वदेवत्या इति सर्वदेवत्या इन्द्रासूरा इत्यैन्द्रासूराः श्वेतललामा इति श्वेतललामाः तूपदाः सोमाय स्वराज्ञ इति स्वराज्ञेः अनोगाः विद्यनः बाहौ अनड्बाहौ इन्द्राग्निभ्यामिति इन्द्राग्निभ्याम् ओजोदाभ्यामित्योजहादाभ्याम् उतारौ इन्द्राग्निभ्यामिति इन्द्राग्निभ्याम् बलदाभ्यामिति बलादाभ्याम् शीरवाहामिति शीरावाहौ अवि इति द्वे इति धेनो इति भौमी इति दिग्भ्य इति दिग्भ्यः वडवे इति द्वे इति धेनो इति भौमी इति वैराजी इति पुरुषी इति धेनो इति भौमी इति वायवे आरोहणवाह विद्यारोहणवाहौ अनड्वाहौ वारुणी इति कृष्णे इति वसे इति अराड्यौ दिव्यौ वृषभौ परिमराविति परिमरौ एकादश प्रातः गव्याः येति लभ्यन्ते छगला कल्माषः गिरिजीभिः विदिकया ते त्वाष्ट्राः सौरीः नवः श्वेताः वसाः अनुबन्ध्या इत्यनुबन्ध्याः भवन्ति प्राज्ञ इत्यैन्द्र अग्नः आश्विनः ते विशालयूप इति विशालयूपे येति लभ्यन्ते तेजोवसीय आयसम्भूतं भूतं छिद्रकेतप्रभानाभान् सम्भान् ज्योतिष्माकस्तेजस्वानादवर्गस्तपन्नभितपन्ने रोचनो रोचमानः शोभनः शोभमानः कल्याणः
వాసికము ఓపచన్ను గుప్పలివి పూజగుండలు తీపుల మోవి తేనెలు తీరని మధుపర్కములు తీపుల మోవి తేనెలు తీరని మధుపర్కములు దాపుగ పెండ్లి ఆడరయ్యా దగుదగు మీకును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము పాడెదమిదనేము మాటలు మీకిద్దరికి మదన మంత్రములు నేటి తలబాలు మీలో మించు నవ్వులు మాటలు మీకిద్దరికి మదన మంత్రములు మేటి తలబాలు మీలో మించు నవ్వులు కాటమైన పులకలు కప్పుర వసంతాలు ఘాటమైన పులకలు కప్పుర వసంతాలు నీటున పెండ్లి ఆడరయ్యా నెరవేరే మీకును లక్ష్మి కళ్యాణము లీలతో పాడెదమిదనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము పాడెదమిదనేము కౌగిలి కౌగిలి మీకు కందువ పెండ్లి చవికే పాగిన కోరికలే పావకోళ్ళు కౌగిలి కౌగిలి మీకు కందువ పెండ్లి చవికే పాగిన కోరికలే పావకోళ్ళు ఆగిన శ్రీ వెంకటేశ అలమేల్ మంగ నీవు ఆగిన శ్రీ వెంకటేశ అలమేల్ మంగ నీవు వీగక పెండ్లి ఆడవయ్యా వేడుకాయ మీకును లక్ష్మి కళ్యాణము లీలతో ఆడెదమిదనేము
त्रयः वासन्ताः सारङ्गाः त्रयः ग्रैष्माः वृषन्तः त्रयः वार्षिकाः कृष्णयः त्रयः शारदाः वृष्टिसक्था इति वृष्टिसक्थाः त्रयः हैमन्तिकाः अवलिप्ता इत्यवलिप्ताः त्रयः शैशिराः संवत्सरायेति संवत्सरायानि वक्षस इति निवक्षसः वै अयथा देवतमित्ययथा देवतम् अग्निं छिनुते येति देवताभ्यः वृष्यते पापीयान् भवति यः यथा यथा देवतं न देवताभ्यायेति वृच्यते वसीयान् भवति आग्नेया गायत्र्या प्रथमां श्रुतिम् अभेति मृसेते दृष्टुभा द्वितीयां जगत्या तृतीयाम् अनुष्टुभे चतुर्थीं पङ्क्त्या पञ्चमीं यथा देवतमिति यथा देवतं एव अग्निं चिनुते न देवताभ्यायेति वृच्यते वसीयान् भवति इडायै वै एषा विभक्तिरिति विभक्तिः पशवः इडा वसुभिरिति वसुभिः एनं पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथ इयं वै पूर्णाहुतिः तस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। చిన్నవాడు కై కొనడటే అప్పక చూచినవాడు తగోలకేలమానినే కప్పురమిచ్చినవాడు కై కొనడటే చెప్పి పంపినట్టివాడు చేరి ఇంటికి రాడటే చెప్పి పంపినట్టివాడు చేరి ఇంటికి రాడటే ఇప్పుడింత విరహాన నేల పొరలేవే చెప్పి పంపినట్టివాడు చేరి ఇంటికి రాడటే ఇప్పుడింత విరహాన నేల పొరలేవే అలమేలు మంగవు అలమేలు మంగవు అలమేలు మంగవు నిన్నాతడేమి ఎరగడా
పెట్టినట్టివాడు చెనకడటే బాసరిగి నిన్ను గూడే వచ్చి శ్రీ వెంకటేశుడు బాసరిగి నిన్ను గూడే వచ్చి శ్రీ వెంకటేశుడు ఈ సుత్తికి నవ్వి నవ్వి ఏల పోరలేవే వాసరిగి నిన్ను గూడే వచ్చి శ్రీ వెంకటేశుడు ఈ సుత్తికి నవ్వి నవ్వి ఏల పోరలేవే అలమేలు మంగవు అలమేలు మంగవు అలమేలు మంగవు నిన్నాతడే బియరగడా ఎలమిని ఎడకాతడు ఇచ్చకుడే కదవే
सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ